ओम गं गणपते नमः। ओम त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च त्वमेव त्वमेव विद्या द्रवणं त्वमेव त्वमेव सर्वं मम देव। श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किं कुर्वत् संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनं ब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुम व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमताम्। अत्र असुरा महेश्वासां भीमार्जुनसमायुधि युधानो विराटस्य द्रुपदस्य महारथः धृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरोहितकुन्तीभोजस्य शैब्यस्य नरपुङ्गवः युधामन्युस्य विक्रान्त उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयास्य सर्व एव महारथाः। अस्माकं तु विशिष्टाय ये द्विजोत्तमनायकात् मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामात् विकर्णस्य सौमदत्तिस्तथैव च। अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरचितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरचितम्। अनेषु च सर्वेषु यथा भागं स्थिता भीष्ममेवाभिरच्छन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्ध पितामहः सिंहनादं विनदोच्चे शङ्खदध्मो प्रतापवान्। तथा शङ्खास्य भैर्यस्य पडवानक गोमुखात् सहसैवाभ्यन्यन्त सशब्दस्तुमल्लो अभवत्। तथा श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदद्मधु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषः मणिपुष्पकौ काश्यस्य परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटस्य सात्यक्यश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वस्य पृथ्वीपते सौभद्रस्य महाबाहो शङ्खान् दद्मुः पृथक् पृथक्। सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत नभस्य पृथ्वीं चैव तुमुलो व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्धम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदं माह महीपते। अर्जुनोवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युतः यावदेतान्निरीक्षेऽहं योद्धुकामान् स्थितान् कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे। योत्स्यमानान् वेत्स्येऽहं य एते अत्र समागता धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशन भारतः सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम्। उवाच पार्थ पश्येतान् समवेतान् कुरुनिति। तत्रापश्यत् स्थितान् पार्थ पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् स्थितान् कृपया पर्याविष्टो विषीदन्निदं ब्रवीत्। अर्जुनोवाच दृष्टेमं स्वजनं कृष्ण युक्तं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मेरो हर्षस्य जायते गाण्डीवं स्रंसते हस्तात्वक्चैव परिदहराते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे।
न कांक्षे विजयं कृष्णं न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमे अवस्थिता युद्धेऽस्न प्राणस्त्यक्त्वा धनानि च आचार्या पितरः पुत्रस्तथैव च पितामहा मातुला श्वशुरा पौत्रा स्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घन्तोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते निहतधार्तराष्ट्रान् का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहत चेत् कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृतमधर्मो अभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुले स्त्रियः स्त्रीषु दुष्टासु वार्ष्णे जायते वर्णशङ्करः शङ्करो नरकायैव कुलङ्गानां कुलस्य च पतन्ति पितरो हरोषां लुप्तपिण्डोदक्रिया दोषे रहते कुलङ्गानां वर्णशङ्करकारके उत्सादन्ते जाति धर्मात् कुलधर्मस्य शाश्वता उत्तनकुलधर्माणां मनुष्याणां जनार्दन नरके अनियतं वासो भवतीत्यनुशुश्रुम् अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्धता यदि माम प्रतीकारं शस्त्रं शस्त्रपाणय धार्तराष्ट्रारणे हन्यस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपविशत विसृज्य सहस्रं चापं शोकसंविघ्नमानसः अथ द्वितीयोऽध्यायः तं तथा कृपयावेष्टं श्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विस्मये समुपस्थितम् अनार्यजुष्टं स्वर्ग्यं कीर्तिकरमर्जुन क्लैब्यं मा स्म गमः पार्थ नैतत्त्वयुपपद्धति क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुनवाच कथं भीष्मोऽहं सङ्ख्ये द्रोणं च मधुसूदन अथ द्वितीयोऽध्यायः तं तथा कृपयावेष्टं श्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विस्मये समुपस्थितम् अनार्यजुष्टं स्वर्ग्यं कीर्तिकरमर्जुनात् क्लैब्यं मा स्म गमः पार्थ नैतत्त्वयुपपद्धति क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुनवाच कथं भीष्मोऽहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावात् श्रेयो भोक्तुं भैक्ष्यन्ति लोके हत्वार्थकामास्तु गुरूनिह भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्म कतरन्नो गरियो यद्वा जयं यदि वा नो जयेयो यानेव हत्वा न जिजीविषं स्तेव अस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयस्याने स्थितं ब्रूहि तन्मे शिष्यस्ते अहं साधि मां त्वाप्रपन्नं न हि प्रपश्यामि ममापनुद्धाद्धच्छोकमुच्छेषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं संजय उवाच एवमुक्तः ऋषिकेशं गुडाकेशः परन्तप न यस्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः तमुवाच केशपहर्षण्येव भारतसेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः
श्रीभगवानुवाच अशोचन्यान्वशोच्यस्त्वं प्रज्ञावादंस्य भाषसे गतासूनगतासूंस्य नानुशोचन्ति पंडिता न त्वेवाहं जातु नाशं न त्वं नेमि जनाधिपा न चैव न भविष्यामः सर्वे व्यमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुहुराति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमापायिनो अनित्यांस्तेस्तेच्छस्व भारत यम हि न व्यथयन्तेति पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सो अमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतो उभयोरपि दृष्टो अन्तस्त्वन्नयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशं यस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्युक्ता शरीरिणः अनासीनो अप्रमेयस्य तस्मादोऽध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूय अजो नित्य शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे वेदात्मविनाशिनं नित्यं य एनमजं व्यं कथं स पुरुषः पार्थकं घातयति हन्ति कं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्तापो न शोषयति मारुतः अच्छेद्यो अयं दाहरो अयं क्लेद्यो अश्वस्य एव च नित्यः सर्वगतः साडुरोचलो अयं सनातनः अव्यक्तो अयं चिन्तो अयं विकारो अयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युध्रुवं जन्म मृतस्य च तस्मात् परिहारे अर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैन मन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यं वध्यो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेच्य न विकम्पितुमर्हसि धर्म्याधियुद्धाच्छेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपन्नं स्वर्गद्वारं पावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं न हित्वा पापं वाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्यां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते व्याद्रणाधुपरतं स्यन्ते त्वं महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहुन्यवदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नो किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा न वा भोक्ष्यसि महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुखे समे कृत्वा लाभालाभो जय जयो ततो युद्धाय युज्यस्व नैवं पापं वाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धयात्मयुक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेक्यः कुरुनन्दन बहुशाखाहारानन्तास्य उद्धयो अव्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चित वेदवादार्थात् पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रिया विशेष बहुलं भोगेश्वर गतिं प्रति भोगेश्वर प्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते
त्रैगुण्यविषयात् वेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तमाम सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भुर्मा ते संगो अस्त्वकर्मणि योगस्य कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धे सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण हरावरं कर्म बुद्धि योगात् धनञ्जय बुद्धौ शरणमन्विच्य कृपणा फलहेतव बुद्धियुक्तो जहाति उभयेषु कृत दुष्कृते तस्मात् योगाय युज्यस्व योग कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति नामयम् यदा ते मोहकल्लं बुद्धिर्व्यतितरेष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधा वज्रा बुद्धिस्तदा योगं वाप्स्यसि। अर्जुनवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशवत्न स्थिति किं प्रभाषेत किमासीत् व्रजेत किं। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्ट स्थितप्रज्ञस्तदुच्यते। दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृह वीतराग भय क्रोध स्थितधीर्मुनिरुच्यते। यत् सर्वत्रानभिस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहर्ते चायं कूर्मो अङ्गानीव सर्वश इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यद्दोहरापि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि परमार्थीनि हरन्ति वृषभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसं संज्ञस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तस्तु विषयानिन्द्रियश्चरण आत्मवशैर्विधेय आत्मा प्रसादं धिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्रासो बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिर्शान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमि वाम्भसि। तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतु मुने। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यत् सर्वान् पुंश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिं धिगच्छति। एषा ब्राह्मी स्त्रीः पार्थ नयनां प्राप्य विमुह्राति स्थित्वास्यामन्तकाले अपि ब्रह्मनिर्वाणमृच्छति। अथ तृतीयोऽध्याय। अर्जुनवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिर्मोहसीव मे तदेव वद निश्चित्य येन श्रेयो अहमवाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधात् निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भान्निष्कर्म्यं पुरुषो अश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कञ्चित् क्षणमपि जातुं तिष्ठत्य कर्मकृत् कार्यते ह्रावशः कर्म सर्वप्रकृतिर्जयगुणे।
कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण इंद्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मयोगं सक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः। यज्ञार्थात् कर्मणो अन्यत्र लोके अयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर। स यज्ञ प्रज्ञा श्रेष्ठ पुरोवाच प्रजापति अनेन प्रसविष्यध्वमेशो अस्पृष्ट कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयःपरं वाप्स्यथ इष्टान् भोगान् वो देवा दास्यन्ते। यज्ञभावितः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जते ते त्वघं पापा ये पञ्चत्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं। तस्मात् सर्वं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्ततीह। यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवितः। यस्त्वात्मरतिरेव स्यादात्मतृप्तस्य मानवः। आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतिनार्थो नाकृति नेह कश्चन। न चास्य सर्वभूतेषु कश्चिदर्थोपाश्रयः। तस्मादसक्तः श्रुतं कार्यं कर्म समाचर। अशक्तो हराचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव हि संसिद्धिमाश्रिता जनकादयः। लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः। स यत्प्रमाणं कुर्ते लोकस्तदनुवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तं वाप्तव्यं वर्तत एव च कर्मणि। रतिराहं न वर्तेयं जातो कर्मण्यत्यन्द्रितः। मम वर्तमान वर्तन्ते मनुष्या पार्थ सर्वशः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यामिमा प्रजा। सक्तः कर्मण्या विद्वांसो यथा कुर्वन्ति भारत। कुर्याद्विद्वांस्तथा सक्तस्येकेषु लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेद ज्ञानं कर्मसंगिनां। जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरण। प्रकृते क्रियमाणानि गुणे कर्माणि सर्वश अहंकारविमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभाग गुणावगुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतिर्गुणसम्मूढः सज्जते गुणकर्मसु। तान् कृत्स्नं विदो मन्दान् कृत्स्नं भिन्न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतव्यरात्। ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः। श्रद्धावन्तो अनसूयन्तो मुच्यन्ते ते अपि कर्मभिः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टते स्वस्य प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्न वशमागच्छेत्
तो ह्रास्य परिपंथिनो श्रेयान् स्वधर्मो विगुण परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह। अर्जुनवाच अत केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्री भगवानुवाच काम एष क्रोध एष रजोगुण समुद्भव महासनो महापाप्मां विधेनमिह वैरिणम् धूमेना व्रियते वह्निर्यथा दर्शो मलेन च यथैर्भेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणा निलेन च इंद्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयतेष ज्ञानमावृत्य देहिनम् तस्मात्त्वमिन्द्रियाण्यादौ नियम्य भर्तर्षभ पाप्मानं प्रजहिरोनं ज्ञानविज्ञाननाशनम् इंद्रियाणि पराण्याहुरीन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु सत् एवं बुद्धे परं बद्ध्वात् सन्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहं वयं विवस्वान्मनवे प्राह मुनिरिक्ष्वाकवे अब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः स काले निह महता योगो नष्टपरन्तप स एवायं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तो असि मे सखा चेति रहस्यं ह्रोतदुत्तमम्। अर्जुनवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजो अपि सन्नव्ययात्मा भूता नामीश्वरो अपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममाया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेव यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागतात् ये यथा मां प्रपद्यन्ते तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षतन् कर्मणां सिद्धिं यजन्त ये देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्धे कर्तारं वयं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वतरं कृतं किं कर्मेति कवयो अप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोच्यसे अशुभात् कर्मणो हरापि बोद्धव्यं च विकर्मणः कर्मणस्य बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नं कर्म कृतः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धः कर्माणं तमाहो पंडितं बुद्धा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तो अपि नैव किञ्चित् करोति सः निराशीर्यत् चित्तात्मा त्यक्त्य सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धो च कृत्वापि न निबध्यते गतसंज्ञस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मा हविर्ब्रह्माग्नो ब्रह्माणा हुतं ब्रह्मोवतेन गन्तव्यं ब्रह्मा कर्म समाधिना
दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञा वापरेत् यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीन्द्रियाण्यन्येत् संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञयोगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञस्येतयः संसितव्रतः अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणपानगतिर्द्वा प्राणायामपरायण अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वे अप्येते यज्ञविदो यज्ञक्षपितकल्मषात् यज्ञशिष्टामृत उजोत् यान्ति ब्रह्मा सनातनं नायं लोक्यस्य यज्ञस्य कुतो अन्यः कुरुषोत्तमः एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्म जानविद्धि तान् सर्वाण्येवं ज्ञात्वा विमुच्यसे श्रेयान् द्रव्यमयाज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन होतान्यशेषेण द्रक्ष्यस्यान्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृतं सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेधांसि समिद्धो अग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धिकालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः शयतेन्द्रियं ज्ञानं लब्ध्वा परां शान्तिं चिरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानस्वच्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हरस्थं ज्ञानासीनात्मनः चित्त्वेव संशयं योगमातिष्ठोतिष्ठत् भारत अथ पंचमोऽध्यायः अर्जुनवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यासः कर्मयोगस्य निःश्रेयस्करा उभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगो पृथक् बाला प्रवदन्ति न पंडिता एकं वाप्य स्थितः सम्यगुभयोर्विन्दते फलम् उत्साङ्ख्ये प्राप्यते स्थानं तदोगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुं योगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन्
जिघ्रन् शृण् गच्छन् स्वपं श्वसन् प्रलपन् विसृजन् गृहन्नुन्मिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयेत् ब्रह्माण्याधाय कर्माणि संगत त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्धया केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगत त्यक्त्वात्मशुद्धे युक्त कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कार्येण न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुहुराति जन्तवत् ज्ञानेन तु तज्ज्ञानं येषां नासीत्मात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तदात्मानस्तन्निष्ठास्तत्परायणा गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धुतकल्मषाः विद्याविनयसम्पन्ने ब्रह्माणे कविहस्तिनि सुनीते चैव स्वपाके च पंडितः समदर्शिनः एव तैर्जितः सर्गोत्न येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्मा तस्माद् ब्रह्माणि ते स्थितः न प्रहस्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिर्समूढो ब्रह्माविद् ब्रह्माणि स्थितः ब्रह्मस्पर्शे स्वशक्तात्मात्म विन्द्यत्यात्मनि यत् सुखं स ब्रह्मा योगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनयत् एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः यो अन्तःसुखो अन्तरारामस्थान्तर्ज्योतिरेव यः स योगी ब्रह्मा निर्वाणं ब्रह्मा भूतो अधिगच्छति लभन्ते ब्रह्मा निर्वाणविषयः क्षीणकल्मषः छिन्नद्वैधा यतात्मानः सर्वभूतहिते रतः कामक्रोधयुक्तानां यतीनां यत् चेतसाम् अभितो ब्रह्मा निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्ब्रह्माश्चक्षुश्चैवान्तरे भ्रुवो प्राणापानो समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनोत्मबुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधो यत् सदा मुक्त एव सत् वक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यत् स सन्न्यासी च योगी च न निर्गीर्णचक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्रासन्न्यस्तसंकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते योगारूढस्य तस्मैव समः कारणमुच्यते यदा हि निन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मानात्मानं नात्मानं वसादयेत् आत्मैव हरात्मनो बन्धुरात्मैव रुपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः
ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियत्न युक्त इत्युच्यते। योगी समलोष्टास्मकाञ्चन सुहृन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि न च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जित सततमात्मानं रहसि स्थितः एकाकी यत चित्तात्मा निराशीर्परिग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मना नात्युच्छ्रितं नातिनीचं चैराजिन कुशोत्तरं तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियत् उपवेश्यासने युञ्जाद्धोगमात्मविशुद्धे समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभेर्ब्रह्मचारी व्रते स्थितात् मनः संयम्य मच्चितो युक्त आसीत् मत्परः। इंजनेवं सदात्मानं योगी नियतमानसः शान्तिनिर्वाण परमां मत्संस्थामधिगच्छति। नात्यस्तु योगो अस्ति न चैकान्तमनस्रन्त न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निष्क्रियः सर्वकामेभ्यो युक्त इत्युच्यते। तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत चित्तस्य युज्यतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवयात्म यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद्बुद्धिग्राहमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयं योक्तव्यो योगो अनिर्विणचेतसा सङ्कल्पप्रभवान्यकामास्त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेदबुद्धया धृतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलं स्थिरं ततस्ततो नियम्येतदात्मन्येव वशं नयेत्। प्रशान्तमनसं ह्रोनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतकल्मषं। युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शमत्यन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इच्छते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां भजत्येकत्वमाश्रितः सर्वथा वर्तमानो अपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुनवाच यो अयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थिरां। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्।
श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्राते असंयतात्मना योगो दुष्प्राप्य इति मे मति वश्यात्मना तु यतता शक्यो अवाप्तुमुपायतः। अर्जुनोवाच अयति श्रद्धयोपेतो योगाच्चलितमानस अप्राप्य योगसंसिद्धिः कां गतिं कृष्ण गच्छति। कश्चिन्नो भयविभ्रष्टश्छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो मूढो ब्राह्मण पथिक एतन्वेद संशयं कृष्ण। गतिं कृष्ण गच्छति। कश्चिन्नो भयविभ्रष्टश्छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्माणमतिः एतन्मे संशयं कृष्ण छेतुमहस्य शेषतः त्वदन्य संशयस्यास्य छेता न ह्रावुपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गति तात गच्छति। प्राप्य पुण्यकृता लोकानुसित्वा शाश्वती समः शुचीनां श्रीमतां गेहि योगभ्रष्टो अभिजायते अथवा योगी नामेव कुले भवति धीमताम् इत्यादि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धो कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्रावशो अपि स जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नादत्तमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धिस्ततो याति परां गतिम्। तपस्विभ्यो अधिको योगी ज्ञानेभ्यो अपि मतो अधिक कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मनात् श्रद्धावान् भजते यो मां स मे युक्ततमो मतः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मया शक्तमनः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं ते अहं सविज्ञानमिदं वच्याम्यशेषतः यज्ज्ञात्वा नेहद्भून्यज्ञातव्यं वसिष्यति। मनुष्याणां सहस्रेषु कश्चिद्दत्तति सिद्धेत् यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहङ्कार इत्ययं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतं महाबाहो येदं धार्यते जगतः एतद्धो निनीभूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मतः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं श्रोत्रियमणिगणा इव। रसो अहमप्सुत् कौन्तेय प्रभास्मि शशिसूर्यो प्रणवः सर्ववेदेषु शब्दखे पौरुषं निषुत्। पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावश जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं
धर्मविरुद्धो भूतेषु कामो अस्मि भर्तर्षभ ये चैव सात्विका भावा राजसास्तांश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परं व्ययं देवी ह्रोषा गुणमयी मम मायात्मदुरतया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते ये मां जना सुकृतिनो अर्जुन आर्तो जिज्ञासोऽर्थार्थी ज्ञानी च भर्तर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थमहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आश्रितः स हि युक्तात्मा मामे वानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञाना प्रपद्यन्ते अन्यदेवता तं नियममास्थाय प्रकृत्या नियता स्वया यो यां तनुं भक्तं श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विदधाम्यहम् स तयात्मश्रद्धया युक्तस्तस्याराधनमिहते लभते च ततः कामान्येव विहितान् अंतवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नमन्यते मामबुद्धया परं भावं जानन्तो ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयं नाभिजानाति लोको मामजं वयं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ते ब्रह्मा तद्विद्युत् कृष्णमध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तचेतसाः अथाष्टमोऽध्यायः अर्जुनोवाच किं तद्ब्रह्मा किमात्मात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तं धिदैवं किमुच्यते अधियज्ञः कथं को अत्र देहे अस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयो अस्ति नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्मा परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्मसंज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञो अहमेवात्र देहे देहभृताम्बर अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति स मद्भावं याति नास्त्यत्र संशयः यं चापि स्मरन् भावं त्यज्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितात् तस्मात् सर्वेषु कालेषु मामानुस्मर युध्य च मयर्पितमनोबुद्धिर्मे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा
गामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारमणोरणीयांसमनुस्मरेद्ध सर्वस्य धातारमचिन्त्य रूपमादित्यवर्णं तमसात् परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् स तं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्तयो वितरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्तेदपदं संग्रहेण प्रवच्ये सर्वद्वाराढीत्ने संयम्य मनोहृदित्ने मूर्धन्याधायात्मनः प्राणमास्थितो योगधारणाम् औमित्येकाक्षरं ब्रह्मा व्याहरन्मानुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सतं यो मां स्मरन्ति नित्यसत्न तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मनः संसिद्धिं परमां गतिम् ब्रह्मा भुवनलोक पुनरावर्ति नो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सह युग सहस्रयुगपर्यन्तमहर्यत् ब्रह्माणो विदुत् रात्रियुगसहस्रान्तं ते अहोरात्रविदः जनाः अव्यक्तादव्यक्तात् सर्वाः प्रभवन्त्य हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामात् स एवायं भूत्वा प्रलीयते रात्र्यागमे अवशः पार्थ प्रवृत्त्यहरागमे परस्तस्मात्तु भावो अन्यो अव्यक्तो अव्यक्तसनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विपश्यति अव्यक्तो अक्षर इत्युक्तस्माहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यात्म यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिमावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भर्तर्षभ अग्निर्ज्योतिरः शुक्लषड्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्माविदो जनाः धूमो रात्रिस्तथा कृष्णषड्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतिर्होते जगतः शाश्वते मते एकया यात्यनावृत्तिमन्यया वर्तते पुनः नैते श्रुति पार्थ जानन्य योगी मुहुराति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जन वेदेषु यज्ञेषु तपसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत् सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्धम् अथ नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गृहातमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ज्ञात्वा मोक्ष्यसे अशुभात् राजविद्या राजगृहां पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्मं सुसुखं कर्तुं व्ययम् अश्रद्धाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया तद्मिदं सर्वं जगदव्यक्तमूर्तिना मतस्थानि सर्वभूतानि न चाहं ते स्वस्थिता
न च मतस्थानि भूतानि पश्य मे योगम् ऐश्वरं भूतभृन्न च भूतस्तु ममात्मा भूतभावनः यथाकाश स्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मतस्थानीत्युपधार्य सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पच्चे पुनस्तानि कल्पादो विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्रामिमं कृत्स्नं वशं प्रकृतिर्वशात् न च मां तानि कर्माणि निबन्धन्ति धनञ्जय उदासीन शक्तं तेषु कर्मसु म्याध्यक्षेण प्रकृतिं सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावं जानन्तो मम भूतमहेश्वरम् मोघास मोघकर्माणो मोघज्ञाना विचेतसत्नं राक्षसी मास्त्रीं चैव प्रकृतिं मोहिनीं श्रितात् महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितात् न भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्यं सत्यं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्येन यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहं स्वधाहमौषधं मन्त्रो अहमेवाच्यम् अहमग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामह वेदं पवित्रमोङ्कार इच्छां यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवास शरणं श्वेत प्रभव प्रलयात् स्थानं निधानं बीजमयं तपाम्यहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं च मृत्युश्च सदा सच्चाहमर्जुन त्रैविद्या मां सोमपा पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्ध सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्त्यलोकं विशन्ति एवं त्रयीधर्मानुप्रपन्ना गतागतं कामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये अप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च परोरेव च न तु मामभिजानन्ति तत्त्वेन तस्यवन्ति ते यान्ति देवव्रता देवान् पितृयान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मत्ता जिनो अपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः यत् करोषि यदश्नासि यजुहोषि ददासि यत्तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धुषु सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपश्यसि समो अहं सर्वभूतेषु न मे द्वेष्यो अस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव स मन्तव्यः सम्यग्व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा स स्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीयत् न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य ये अपि सैव पापयोनयः स्त्रियो वैश्यास्तथा श्रद्धास्ते अपि यान्ति परां गतिं किं पुनर्ब्रह्माणा पुण्या भक्ता राजर्षयस्तथा अनित्यं सुखं लोकमिमं प्राप्य भजस्व मां मन्माना भव मद्भक्तोन्मद्धाचि मां नमस्कुरु मामे वेश्यसि युक्तेवमात्मानं मत्परायणः। अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्ते अहं प्रियमाणाय वक्ष्यामि हितकाम्या न मे विदुः सुरगणा प्रभवं न महर्षयः।
अहमादिर्हेत देवानां महर्षीणां च सर्वसत् यो मां जनादिं च वेत्ति लोकमहेश्वरम् अष्टमूढः समर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भावो अभावो भयं चाभयमेव च अहिंसा समता तुष्टिस्तपो दानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधा। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो अविकम्पेन योगेन युज्यति नात्र संशयः। अहं सर्वस्य प्रभो मतः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहं ज्ञानजं नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुनवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवात् स्वयमेवात्मनात्मानं वेत्तः त्वं पुरुषोत्तमः भूतभावनभूतेश देवदेव जगत्पते वक्तुर्महस्य शेषेण याभिर्विभूतिभिर्लोकानिमास्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिस्त्वं सदा परिचिन्त्यन केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिहेतने शृण्वतो नास्ति मे अमृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याहरात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्यन्तो विस्तरस्य मित् अहमात्मा गुडाकेशन सर्वभूताशय स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषं रविरंशुमान् मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदो अस्मि देवानामपि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरश्चां वस्तूनां पावकश्चास्मि मेरुशिखरीणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मीकमक्षरम् यज्ञानां जपयज्ञो अस्मि स्थावराणां हिमालयात् अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः समस्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुकव्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकी अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमसंयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगोन्द्रो अहं वनते यस्य पक्षिणाम् पवनः पवतामस्मि रामः सहस्रभीतामहं रुद्राझषाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामाधीरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां प्रवदतामहं अक्षराणामकारो अस्मि द्वन्द्वः समासि कस्यच अहमि वाच्य कालो धाता अहं विश्वतो मुखः मृत्यु सर्वहरश्चाहमुद्भवस्य भविष्यतां कीर्ति श्रीवाक्च नारीणां स्मृतिर्मेधा धृति क्षमात् वृत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षो अहं ऋतूनां कुसुमाकरः धूतं छलतामस्मि तेजस्तेजस्विनामहं जयो अस्मि व्यवसायो अस्मि सत्त्ववतामहं विष्णूनां वासुदेवो अस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनां उशना कविः
दंडो दमयिता नस्मिनिति रश्मि जिगीषतां मौनं चैवास्मि गृहाणां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदमर्जुन न तदस्ति विना यत्तस्यान्मयात्मभूतं सचराचरं नान्तो अस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देशतः प्रोक्तो विभूतिर्विस्तरो मया यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा ततदेवावगच्छन्त्वं मम तेजो अंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन इष्टभ्यामिदं तिष्ठन्मेकांशेन स्थितो जगत् अथैकादशोऽध्यायः अर्जुनवाच मदनुगृहाय परमं गृहम् अध्यात्मसङ्गीतं यद्योक्तं वचस्तेन मोहो अयं विगतो मम भवाप्यो हि भूतानां श्रुतो विस्तरसो मया ततः कमलपत्राक्ष महात्म्यमपि चाव्यम् एवमेतद्यथाय त्वमात्मानं परमेश्वरात् द्रष्टुमिच्छामि ते रूपमहेश्वरं पुरुषोत्तमात् मन्यसेत् यदि शक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानं व्ययं श्रीभगवानुवाच पश्य मे पार्थ रूपाणि सत्सो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसुरुद्रान् अश्विनो मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्यश्चाराणि भारत एकस्तं जगत्कृत्स्नं पश्चात् सचराचरं मम देहे गुडाकेश च न द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषात् दिव्यं ददामि ते चक्षु पश्य मे योगमेश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिं दर्शयामास पार्थाय परमं रूपमहेश्वरम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्धतायुधं दिव्यमाल्यम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं दिव्यसूर्यसहस्रस्य भवेदुपदितः यदि भासरदिशि स्यात् भासस्तस्य महात्मना तत्रैकशं जगत्कृत्स्नं परिभक्तमनेकधा अपस्य देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मावृष्टो विष्णुमा धनञ्जय प्रणम्य शीर्षा देवं कृताञ्जलि भाषत अर्जुनवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माण्डविशं कमलासनस्थ प्रशंस्य सर्वानुरङ्गाश्च दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्त्वादिं पश्यामि विश्वेश्वर विश्वरूपं किरीटिनं गदिनं चक्रिनं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दृढनिक्षं समन्तादीप्तं नराकद्युतिं प्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमेव शाश्वतधर्मगुप्तः सनातनस्त्वं पुरुषो मतो मयि अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुं सहिष्णुनेत्रं पश्यामि त्वां दीप्तहुताशभक्तं स्वतेज विश्वमिदं तपन्तं धावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वैकेन दशस्य सर्वात् दष्ट्वाद्भुतं रूपमुग्रं तवेतं लोकत्रयं प्रवेदितात्महात्मना अमीहित त्वां सुरसंगा विशन्ति केचित् भीता प्राञ्जल्यो गृह्णन्ति स्वस्ति त्वां महर्षिसिद्धसंगा स्तुवन्ति त्वां स्तुभिः पुष्कलाभिः रुद्रादित्यात् वसो ये च साध्यात् विश्वे अस्मिनो मारुतश्चष्टमपास्यत् यच्छर्व रुद्रादित्या वसो ये च साध्यात् विश्वे अस्मिनो मरुतश्चष्मपास्यत् गन्धर्वच्छा सुरसिद्धसंगा विच्छन्ति त्वां विस्मिताश्चैव सर्वे रूपं माते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुधरं बहुद्रष्टा करालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नवस्पृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रवर्तितान्तरात्मा धृतिं न विन्दामि समं च विष्णुः द्रष्टा करालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च सर्वप्रसिद्ध देवेश जगन्निवास अमि च त्वं धृतराष्ट्रस्य पुत्रः सर्वेश वामनिपालसङ्गे विष्णु द्रोणपुत्रस्तासो सास्मदीयेरपि युधमुख्ये वक्त्राणि ते त्वर्मणा विशन्ति
दष्टाक्रामानि भयानकानि केचिद्वलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितरुत्तमाङ्गे यथा नदीनां बहवो अमुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तमामि नरलोकवीरा विशन्ति विक्राणं ज्वलन्ति तथा प्रतिदिनं जलं पतङ्गात् विशन्ति नाशाय समृद्धिवेगात् नाशाय विशन्ति लोकास्त्वापि वक्तानि समृद्धिवेगात् लेलिराशे ग्रसमानः समन्ता लोकान् समग्रान् वदनर्जुलद्वितयो भ्रापुरे जगत् समग्रं वासस्तुग्रा प्रतपन्ति विष्णु आख्यायमेको महानुरूपो नमो अस्ति देव प्रसिद्ध देवर प्रसिद्ध विज्ञातमिच्छामि हन्तमाद्धं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालो अस्मि लोकचक्रिदो लोकान् समाहर्तुमिह प्रवृत्त इत्यपि त्वां न भविष्यन्ति सर्वे अवैस्ता प्रत्यनिकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुभुङ्क्ष्व राज्यं समृद्धं मये वेत्ते निहितः पूर्वमेव निहितमात्रं भवस्वे साचिन् दृढं च विश्वं च रथं च कर्णं तथान्यनपि योध वीरन् मया हतास्तं मयि हतास्तं जयिमा वितिष्ठ युद्धस्व जेता श्रेणेश पत्नान् सञ्जीवात् एच स्थित्वा वज्रं केशवस्य कृताञ्जलिर्वेपमानः किरीटित् नमस्कृत्वा भूय एवा कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन स्थाने ऋषिकेशत्वा प्रकृत्या जगत् प्रहस्यतु निरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा कस्माच्च तेन महात्मना गृह्यसे ब्रह्माण्डव्याप्यादि करते अनन्तदेवस्य जगन्निवास त्वमक्षरं सदा सतत्परं यत् तमादिदेव पुरुष प्राणस्तमस्य विश्वस्य परं निधानं वित्तासि वेदं च परं च धाम त्वया तदं विश्वनन्तरूपं वायुरग्निवर्णशाङ्क प्रजापतिस्तं प्रपितामहश्च नमो नमस्ते अस्तु संस्कृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादस्पृष्टस्ते नमो अस्ते सर्वत एव सर्व अनन्तवीरमितविक्रमस्त्वं सर्वं समाप्नोषि ततो असि सर्वसखेति मत्वा प्रथमं यदित्यं हे कृष्ण हे आदो हे सखेति अजानतं महिमानं तवेदं वापि तवेदं मया प्रमादात् प्रणयेन वापि इच्छावासार्थं सत्कृतोऽसि विहारशयासनभोजनेषु एको अथवाप्यच्युत तत्समक्षं तच्छामये त्वामहं प्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुगरीयान् न त्वत्तमोऽस्ति व्यधिको कुतो अन्यो लोकत्रयेऽपि प्रतिप्रभाव तस्मात् प्रणयं परिधाय कायं प्रसादे त्वामहमि सुमीड्यं पितेव पुत्रस्य सख्यो प्रियप्यारे हसि देवसोढम् अदृष्टपूर्वमसि तोऽस्मिन् दृष्ट्वा भयेन च प्रवृत्तं मनो मे तदेव मे दर्शय देवरूपं पश्य देवस्य जगन्निवास किरीटिनं गदिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो समर्थित श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्धं नयन्मे त्वदन्येन दृष्टपूर्वं न वेदैज्ञ ध्यानेन च क्रियाभिर्न तवो भृगे एवं रूपशक्यहं लोके द्रष्टुं तदन्येन प्रयोगप्रेरिमाते यथा माच भाव दृष्ट्वा रूपं घोरमृदुं वेदं व्यपीतभिः प्रीतमनः पुनस्तं तदेव रूपमिदं प्रपश्येत् संजय उवाच उत्तरदिनं वासुदेवस्त्वक्त्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास च वैतमेनं भूत्वा पुनः सौम्य अपूर्वमात्मा अर्जुनवाद दृष्टेदं मानुषं रूपं तव सम्यं जनार्दन इदानीमस्मि समृता सजिता प्रकृतिं गतः श्रीभगवानुवाच सुदर्शनितं रूपं दृष्टवांसि यन्मं देवाप्यस्वरूपस्थितं दर्शनकाङ्क्षिणात् नाहं वेदन तपसा न दानेन न त्यज्या शक्य एवं विधो द्रष्टुं दृष्टवांसि मां यथा भक्त्या तुन्या शक्य अहं विधो अर्जुन ज्ञातुं द्रष्टुं तदच तत्त्वेन ज्ञातुं द्रष्टुं च तत्त्वेन प्रेष्टुं च परन्तु मत्कर्म मद्भक्त्या संवहित निर्वैरः सर्वभूतेषु यश मामेति पाण्डवा अथ द्वादशो अध्याय अर्जुनवाच एवं सततयुक्ता ये भक्त्वास्तां पर्युपास्ते चाप्यच्छन् भक्तुं तेषां योगमित्तमा श्रीभगवानुवाच मया विष्णुने मामुक्त्या उक्ता उपास्ते सद्यः प्रेप्यतास्ते मे युक्ततमा मते त्वच्छनमेष भक्तुं पर्युपास्ते सर्वत्र गमचिन्तं च कुटस्थमुचरं धं शून्यं दिगां सर्वत्र सम्बुद्धया ते प्राप्नुवन्ति मामे सर्वभूतेतरता क्लेशस्तेषां व्यक्ता शक्त्येषां
अव्यक्त्यायि गदृदिगं देवब्धिर्वाप्यते तु सर्वाणि कर्माणि मे स्नष्टमत्प्रायङ्गिमां ध्यान्ते उपासते येषां धर्ता मृत्युसंसारसागरात् भावमेचिरात् पार्थ मया वेच्येषां मेव मनरस्मे निवेशय निश्चेषमेव त्रिलुधं नश्यन्ते चित्तं समाधातुं न शक्नोषि मैस्त्र्यम् अभ्यास युगं दत्तुमामि शाप्तन्याय अभ्यासेऽप्य समर्थसि मत्कर्मपरमो मदर्थमपि कर्माणि कुर्वन्ति मांससि अहेः शक्तोषि कर्तुं मनुमाश्रितः सर्वकर्मफलदेहां ततो कृतात्मानं श्रेयज्ञानमभ्यासाङ्गेन ध्यानविशेषते ध्यानकर्मफलदेहाः शान्तिरनन्तरम् अदृष्टा सर्वभूतानां मत्र च निर्मूलनहङ्कार संदिक्ष्वच्छमे सन्तुष्टाष्टं सत्यं योगे आत्मा दृढस्य अर्पितमोद्रियो मद्भक्तस्य प्रियः यस्मान्तो लोको लोकान् द्वितीय च समासभयाधिमुक्त्यास्यां प्रियान्पेच सुदासुदासुगत तथा सर्वभक्ति भक्त्या स्वयं प्रिय विश्वतिं देशिनी सुविष्णिकास्ति सुवासे प्रति भक्तिमाने स्वयं प्रिय समसत्रे च मित्रे च मानव पानो शत्रुं शुद्धियो समसंवर्त तन्दाश्रमं सन्तुष्टयेन निकेते श्रीमती भक्तिमाने प्रियनरा हेतु धर्ममेदमे थक्तं प्रियपास्ते सिद्धानमत्मा भक्तास्ते यति प्रिय ओम जय महाराधा श्री ओम अथ त्रयोदशोऽध्यायः श्री भगवानुवाच इदं शरीरं कौन्ते क्षेत्रमिति विधीयते तद्वत्तितं प्राहु क्षेत्रज्ञेति तद्विद क्षेत्रज्ञं चापि मां विद्युत् सर्वक्षेत्रेषु भारत क्षेत्रज्ञेर्ज्ञानम् एतज्ज्ञानं मतं मम तत्क्षेत्रं यच्च अतिरिक्यद्विकार्यत सेतस च एतत्प्रभास एतत्समासेन विष्णु ऋषिभिर्विविधा गीतं छन्दोर्विविधे पृथक् ब्रह्मासूत्रपदस्य हेतुर्मद्रिमिष्यते महावृत्तनहङ्कारो बुद्धिर्व्यक्तिमच इन्द्रियाणि दशकं च पञ्चेन्द्रियगोचरा इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतन द्वितीये च क्षेत्रं समासेन शैकामुदाहृतम् अमानित्वं दम्मित्वं हिंसा शान्तिराजम् आचार्योपासनं शौचं स्थैर्यमात्मनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कारः एव च जन्ममृत्युजरा व्याधिदुःखदर्शनम् अशक्तिर्न विश्वङ्गस्य पुत्रदारगृहादिषु नित्यं च समुचितत्वमिष्टानिष्टो पत्रसु मयि चान्येन योगिन भक्तिर्विचारणे वित्तदेव सेवित्वमर्दिर्जन संसदि अध्यात्मज्ञान नित्यं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तं ज्ञानं हेतोऽन्यथा एवम् एतत् प्रवक्ष्यामि यज्ज्ञात्वं मृत्युमस्मृति अनादिमत्परं ब्रह्मा न सत्तना सदुच्यते सर्वतः पाणिपादं तत्सर्वतो अक्षिश्रीमुखं सर्वतः श्रुतिमल्लोके सर्वावृत्ति तिष्ठति सर्वेन्द्रियगुणावासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्वैश्चैव निर्गुणं गुणभक्ति च बहिरन्तस्य भूतानां चरमेव च सूक्ष्मत्वात् तद्विज्ञं दोषं चान्तिके च अव्यक्तं च भूतेषु विभक्तिमिव च स्थितं भूतभर्ति च तदेकं ग्रसिष्णु प्रविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञानगम्यं हृदि सर्वस्वविष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञं चोक्तं सतः मद्भक्तात्म एतद्विज्ञाय मद्भायोपपद्यते प्रकृतिं पुरुषं च विद्यनादिवापि विक्रांत विद्धि प्रकृति समान कार्यकरणकर्तृत्व हेतु प्रकृति उच्यते पुरुष दुःखानां भक्तित्व हेतु उच्यते पुरुष प्रकृतिस्ते एवं ते प्रकृति ज्ञानगुणां कारणं गुणसंगस्य शब्दशब्दानुजन्मस्वरूप द्रष्टानुमन्ता च भर्ता भक्ता महेश्वर परमात्मेति जाव्यक्तो देहेऽस्मिन् पुरुषः पुरा एवं व्यक्ति पुरुष प्रकृतिं च गुणैः सर्वथा वर्तमानो अपि न स भूय विजाते ज्ञानेनात्मनि पश्यन्ति केचिदात्मनमात्मना अन्ये सांख्येन योगिन कर्म योगिन चापरे अन्ये द्विम जानन्ति श्रुतानि बहुपासते तेऽपि चात्यन्तरन्ते मृत्युं श्रुतिप्राणा यावत् संजाति किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्रज्ञ संयोगात् तद्विद्धि भर्तर्षभः समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यह पश्यति च स पश्यति समपश्यन्नि सर्वत्र समवस्थित मिश्रं न हिनस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तत्मानं कर्तारं स पश्यति यदा भूतपृथग्भावमेकस्मनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वात् निर्गुणत्वात् परमात्मायं यः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं साक्षादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मनोपलिप्यते तथा प्रकाशत्यैककृष्णं लोकमिमं रविक्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रज्ञेरे मन्त्रं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च विदयान्ति ते परं चतुर्दशो अध्यायः श्री भगवानुवाच परम भूय प्रवक्ष्यामि ज्ञानानां ज्ञानवत्त्वं ज्ञातं मुने सर्वे पुरां सिद्धिमतः गता इदं ज्ञानमुपासित मम साधर्म्य अगाधात् न सर्गेऽपि नोपजाते प्रलये न विशन्ति च मम योनिर्मद्ब्रह्मा तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारतः सर्वयोनिषि कौन्तेय मूर्तयः स भवन्ति या तासां ब्रह्मा महादेव निरहं बीजप्रदापिता सत्त्वं रजस्तमः इति गुणाः प्रकृतिसम्भवाः निबन्धन्ति महाबाहो दैनं यं तत्र सत्त्वं निर्गुणत्वात् प्रकाशक मनाम्यहं सुखसंज्ञेन बध्नाति ज्ञानसंज्ञेन चानक रजो रागात्मकं विद्धि तृष्णा समुद्भवं तन्निबध्नाति कौन्तेय कर्मसंज्ञेन दैनं त्वमस्य ज्ञानं विद्धि सर्वमोहनं
तमस्तु ज्ञानजं विद्धि मौनं सर्वदेहिनं प्रमादरसनिद्राभिस्तन्निमन्नाति भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमृत्युत्तमः प्रमादे संजयति समस्या भूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाशे उपजायते ज्ञानं यदा तदा विद्या द्विविधं सत्यमित्युक्तो लोभः प्रवृत्तिरारम्भः कर्मणां रजस्तानि जानति वृद्धे भरतर्षभ अप्रकाशः प्रवृत्ति से प्रमादो मोह च तमस्य तानि जानति वृद्धे कुनंदन यदा सत्वे प्रवृत्ति तु फलं याति देवृता तत्त्वमिदं लोकं मनोपद्यते रहस्य फलं ज्ञात्वा कर्म संगेषु जाते तथा परिणमस्तमसि मूढ़मसि जाते कर्मणा सुकृत्य साहु सात्विकं निर्मलं फलं रहस्य फलं दुःखं ज्ञानं तमसा फलं सत्त्वात् संजाते ज्ञानं रसोरेव च प्रमाद मोह तमसो भवतो अज्ञानमेव च प्रथम गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टान् पश्यति गुणेभ्यस्य परं व्यक्ति मध्वांसो अधिगच्छति गुणानि तानि तीन देहि देशमध्वं जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतमश्नुते अर्जुनवाच कैर्लिङ्गेऽस्मिन् गुणानि तानि तीतो प्रभवति प्रभो किमाचरा कथं चैतन्यस्मिन् गुणानवतिवर्तते गुणानति वर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डवा न दृष्टि संवृत्तानि नवृत्तानि काङ्क्षति उदासीनो गुणैर्न न विचारते गुणा वर्तन्ते इत्येव तिष्ठति नङ्गते समदुःख सुख स्वस्थ संरक्षास्म काञ्चन तुल्य प्रिय प्रियो धीरस्तुल्यत्मसनस्ति मानवस्तुल्यस्तुल्यं मित्रैर्पक्षो सर्वारं प्रत्यय गुणातीतस्यच्यते मां च व्यभिचारेण योगेन भक्ति योगेन सेवते स गुणान् समेधितान् ब्रह्मा भूयाय कल्पते ब्रह्मा एव प्रतिष्ठां नित्यस्य अवश्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च अथ पंचदशोऽध्याय श्रीभगवानुवाच ऊर्ध्वमूलमधत्नशाखमश्वत्थं प्राहुर्भयं छन्दांसि स्मरणानि यस्तं वेद स वेदवित् अधस्योर्ध्वं प्रसिद्धा तस्य शाखा गुण प्रविधा विषय प्रवाला अधस्य मूलानुसंधानि कर्माणि बंधने सुलुकिन रूपमेश दबलभ्यते नान्तुन जातनि च समप्रतिष्ठा अश्वत्थेन श्रुमसंग शास्त्रेण छित्त्वा तथा पद्मं तत्रिमायत्वं संगतान् विमर्ति भूयत्वं च अर्थं पुरुषं प्रपद्ये यथा प्रवृत्ति पृष्ठा निर्माण महाजस्यं दोषा ध्यात्मनित्य अमृत कामनमुक्त शुद्ध सुंदर विष्णु मूढ़ा पदम्यं तत् निवासे श्रुम शांकन पावका यद्गत्वा न निवर्तते तां परमेवांश जीवलोके जीवता सनातना मनसशान्द्रियाणिस्थान कर्षति शरीर में देवापने तेजावत कामतेश्वर गीतवेतानि संयत्वर गंधनवासात् स्वतं च स्पर्शं च संघामि च अधश्यामनश्यामि विश्वामिश्रेते उत्कमन्तमिष्टं वापुज्ञानं वागुणान्तं गुणान् पश्यन्ति ज्ञानस्य दन्तो यज्ञनिष्ठं पश्चात् मन्यवस्थं वेदन्तो उपकृतात्मनं पश्यन्ति च सदा यदं ते व्यासैक्लमचन्द्रस्य चाग्नो तत्त्वजीवदिवाङ्कं गामस्य भूतानि धारामस्य पुष्णामि च हि सर्वासमोत्र भूत्वा सात्मिक अहं वशुमत्वा प्राणां देवमास्ता प्राणापान समाप्त्य पजामनं चिद्रेण सर्वस्यां यदि सन्निष्टमतः स्थिरं गुणं च वेदस्य वेदस्य सर्वेर वेदो वेदांत हृदय वेदो च अहं जामि पुरुषोलोके स्थराचरय च सर्वाणि भूतानि कूटस्थो अक्षर उच्यते उत्तम पुरुषस्तने परमात्मा दर्तो लोकत्रयमेव सर्वत्र समाचरं कृतं छरादिपि चोत्तमो अतो अस्मिन् लोके वेदे च पुरुषोत्तमः एवं मामेव सम्मूढो जानन्ति पुरुषोत्तमः स सर्वति मम सर्वविद भयति मां सर्वभावना भारते इति विघातनं साधमित्यं बुद्धा बुद्धिमानसिकस्य वार्ता ओम जयमराधाम श्री भगवानुवाच ओम अथ षोडशोऽध्यायः श्री भगवानुवाच अभयं सत्त्व संस्कृति ज्ञान योग विशदानं नमः सिद्धे स्वाध्यायस्य वार्जिम अहिंसास्त्रं प्रवेशसागर शान्तिपेशनं त्या भूतुसुलुतु मार्दहिं चापलं ते क्षमदिति शोचं धो नाति अनन्त भवन्ति समुदयं ने वेतस्य भारत दम्भोदरिपवंश कोधा पार्श्वं च अज्ञानं च अव्यातस्य पार्धसमुद्राश्रयं देवी संपत्ति मुख्या निबंधाय श्री मतमासुज समुदयं ने व्याति श्री पाण्डवदव श्रीलुके समुद्राश्रय च दर्शनोक्त आश्रम पार्थमे स्मृ प्रवृत्तिं च निवृत्तिं च जना विद्राश्रयं सत्यं नाभिचरणं सत्यं ते सुविद्यते असत्यं प्रतिष्ठं ते निश्वरम् अपरस्पर संभूतं किमात्कं महत्कं एतं निष्ठम् अष्टमष्टात्मनारूपे बुद्धिः प्रवृत्ति क्रमाशयते च कामाश्रित दुष्कृतं धम्मं महाधृत्वा सद्गुणाः भवन्ति अश्रीवृथा चिन्तां परम्यां च फलान्तम् उपासते कामभोग परमायतवती निस्साशापा शत्रुवद्धा कामक्रोध प्राणायन्ते कामभोगार्थमना संचरन्मन्यालब्धं प्राप्स्यमनर्थम् इदमस्ति इदमपि मे भविष्यति पुनः धर्मम् असो मया हतः शत्रुनाशे चापराणि सर्वं भोग्यशुद्धं मनवासुखी आढवे जन्मनस्मि कोऽस्ति सदृश्य मया छिदास्यमिदस्यति ज्ञानमित्य अनित्यति भारत मोजा समर्था प्रसक्ता कामभोगस्पतन्तनिक्यस्यो आत्मसंभाषास्तव धर्मामयन्ते यन्ते नाम ज्ञस्य देविना विदुगुरिकम् अहङ्कारं बलं दर्पं काम क्रोधं च संसा मामात् प्रदेशं प्रदेशन्ते वैश्विका
तानम दिवसे कुरन संसारे सुनाधम क्षिपमे जसम सुवाना श्री सुयं सुयास्त्री मुनिया पुनः राजन जन्म मात्र पे कंततो यान नमतिम त्रिविधम केशव द्वारा नासमात्मना कामक प्रवस्था लोभस समाधिरम ते कामक प्रवस्था लोभस तस्मादेत्र्यं त्यजेते त्रिमुक्ते कुंते तुम द्वारे स्त्री विहीन आचरित आत्मा श्रेयसी याति प्रांगति में शास्त्रीय मत्स्य जी वर्तते काम करता न स्नेहाप्ति न सकम न प्रांगति तस्मा शासन प्रमाण ते कार्य के वस्तु ज्ञात्वा शासन तिम कर्म करती आसी अथ सप्तदशोऽध्याय अर्जुनवाद ये शास्त्र विधि मुत्सृज्य यन्ते ध्यान विता तेषां निष्ठा तु का कृष्ण सत्यम आवरयस्तम त्रिभुवनवा त्रिविधा भवति श्रद्धा दहीनां सा स्वभावजा सात्विकी राजसी चैव तेमसी चेति सा तां शृणु सत्त्वानुरूपा सर्वश्रद्धा भवति भारत यजन्ते सात्विका देवानचर छांसी राजसा प्रेतन भूतगणाश्चान्ये यन्ति तामसा जना शास्त्रवित्तं घोरं तप्यन्ति हितपूजना दम्माहंकार संयुक्त कामराग गुलान्विता कर्षयन्त श्रेष्ठं भूतग्रामं चेस मां चैवान्त शरीरस्थं तान् विद्यासुनिश्चयान् आहारस्तपि सर्वस्त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुषत्वबलारोग्य सुखप्रीतिवर्धन रस्या स्निग्धास्त्र हृदा आहार सात्विक्रिया कटवं लवणातिष्णुतीक्ष्णोच्च विधायिन आहार राजश्रेष्ठा दुःखसुखमयप्रदा आतयामं गतरसं पूतिपरोषितं च तथा उच्छिष्टमपि चाम्बितं भोजनं तामसप्रियम् अफलाकाङ्क्षी योग्योऽग्नि विधिदृष्टो युज्यते यष्टमे वेति मनः समाधाय स सात्विक अभिसन्धायते फलं दम्भार्थमपि चैव यत युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विधिहीनं षष्ठानं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरु प्राज्ञपूजनं शौचमार्जनं ब्रह्मचर्यं हिंसा च शारीरं तपोच्यते अनद्वैकरं वाक्यं सत्यं प्रियहितं च यत स्वाध्यायाभ्यसनं च वाङ्मयं तपोच्यते मनःप्रसादः संयत्नं मौनमात्मविनिग्रहः भावसंशुद्धिरेत्येतपोत् भावसंशुद्धिरित्येतत्तपोत् मानसमुच्यते श्रद्धया परया तप्तं तपस्त्रिविधं नरेत् अफलाकाङ्क्षी वियुक्तं सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदम्भेन चैव क्रियते तदिह प्रोक्तं राजसं चलं ध्रुवं मूढग्राह्यात्मनो यत्पीडया क्रियते तव प्रसूतादनार्थं वा तत्तामसमुदाहर्तं दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्युपकारार्थं परदेशे वा पुनः दीयते च परकृष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानं पात्रेभ्यः स दीयते असत्कृतं ज्ञातं तत्तां समुदायर्थं ओम तत्सदिति निर्दोष ब्रह्माण्ड स्मृत ब्रह्माण्डस्तेन वेदस्य यज्ञस्य वेता पुरात् तस्माद्दो मृत्युदाहृत्य यज्ञदान तपक्रियात् प्रवर्तन्ते विधानोक्ता सत्यं ब्रह्मवादिनां तदित्यन्विसन्धाय यज्ञतपक्रियादानक्रिया से विविधात् क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्प्रयुज्यते प्रशस्ते कर्मणि तथा शब्दपार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्यते पार्थ न च तत्प्रेत्य नो इह अथाष्टादशोऽध्याय अर्जुनवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेशात् पृथक् केशिनिषूदना श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणान्
त्याज्यम दोषवदित एके कर्म प्राहुर्मनीषिण यज्ञदान तपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरत सत्तम त्यागो हि पुरुष व्याघ्र त्रिविध संप्रकृतिता यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतन्नपि तु कर्माणि संगत्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु संन्यासः कर्मणोपपद्यते मोहातस्य परित्यागस्तामसः प्रकृतितः दुःखमित्येव यत्कर्म कायक्लेशभ्यात्यजेत् स कृत्वा राशं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं केति अर्जुन संग त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न द्वेष्टे कुशलं कर्म कुशले नानुसज्जते त्यागी सत्त्वसमाविष्टो मेधाविच्छिन्न संशयः न हि देवता शक्यं त्यक्तुं कर्माणि श्रेष्ठ यस्तु कर्मफल त्यागी स त्यागित्य विधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणा फलं भवत्य त्यागिनं प्रत्य न तु सन्न्यासिनां क्वचित् पंचेतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विधाश्च पृथक् चेष्टा जैवं चैवात्र पंचमं शरीरवाङ्मनोभिर्यत्कर्म प्रारब्धे नर अयं वा विपरीतं वा पंचेति तस्य हेतवः तत्रैवं सति कर्तारमात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान्न स पश्यति दुर्मति यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञातर त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधा कर्मसंग्रहः ज्ञानं कर्म च कर्ता च देव गुणभेद प्रच्यते गुणसंख्याने यथावच्छृणु तान्यपि सर्वभूतेषु येनैकं भावं व्ययमिच्छते विभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृतं वदे कस्मिन् कार्ये सक्तं हैतुकं तत्त्वार्थवदल्पं च तत्तां समुदार्थं नियतं संगरहितं रागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राज समुदार्थम् अनुबन्धं क्षयं हिंसां मानवे च पौरुषं मोहादारभ्यते कर्म तत्ताम समुच्यते मुक्तो संगो अनहंवादी धेतु सह समन्वित सिद्धयोर्निर्विकार कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सुर्लुब्धो हिंसात्मको अशुचि हर्ष शोकान्वित कर्ता राश प्रकृतित अयुक्त प्राकृत स्तब्ध सठो नैष्कृतिको अलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं नित्यश्चैव गुणते स्त्रीविधं शृणु प्रोच्यमानं शेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्ये भयाभये बन्धं मोक्षं च या वित्ति बुद्धि सा पार्थ सात्विकी या धर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धि सा पार्थराशि अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश बुद्धि सा पार्थ तामसी धृत्या या धारति मनः प्राणेन्द्रिय क्रिया योगी नाव्यभिचारिण्या धृति सा पार्थ सात्विकी या तु धर्मकामार्थान् धृत्या धारति अर्जुन प्रसंगेन फलाकांक्षी धृति सा पार्थराशि या स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चते दुर्मेधा धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भर्तर्षभ अभ्यासात् ध्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमीव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगाद्धत्तदग्रे अमृतोपमं परिणामे विषमीव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मना निद्रालस्य प्रमादोत्थं तत्तामसमुदार्थं
न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः क्षत्रिभिर्गुणे ब्रह्माणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणे समोदमस्तप शौचं क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मा कर्म स्वभावजम् शौर्यं तेजो धीर्तिर्दाक्ष्यं युद्धे चाप पलायनं दानमीश्वर भावस्य छात्रं कर्म स्वभावजं कृषि गौरच्य वाणिज्यं वैश्य कर्म स्वभावजं परिचरात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मणभिर्त संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयां स्वधर्मो विगुणः परधर्मः स्वनुष्ठितः स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदस्यमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमिनाग्निवार्वितात्म अशक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृह नैष्कर्म सिद्धिं परमं संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासे नैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्ध्या युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषवेदस्य च विक्तसेवितलघ्वासी यत् वाक्कायमानस ध्यानयोगपरो नित्यं वैराग्यं समुपासित अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्मः शान्तो ब्रह्माभूयाय कल्पते ब्रह्माभूत प्रसन्नात्मा न शोच्यति न काङ्क्षति समं सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावनश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मदव्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदं वयं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परा बुद्धियोगमुपाश्रित्य मच्चित्तः सत्यं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् ऋष्यसि अथ चेत्त्वमहङ्कारं श्रोष्यसि विनश्यसि यदहङ्कारमासीत् न योत्स्य इति मन्यसि मिथ्येष व्यवसायस्ते प्रकृतिस्त्वां नियोच्छति स्वभावजेन कौन्तेय निबद्ध स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तथा ईश्वरः सर्वभूतानां हृदयेषु अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि माया त्वमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गृहातरं मया विमिश्रेत् यथेच्छसिताकुरुत् सर्वगृहात्मं भूया शृणु मे परमं वचात्म इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्दाजी मां नमस्कुरुत् मामे वेश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति ते नात्पस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गृहं मद्भक्तेष्वेधास्यति भक्तिं मयि परां कृत्वा मामे वश्यत्यसंशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रकृतमा भविता न च मे तस्मादन्यप्रियतरो भुवि अध्यस्यते च य इमं धर्मं संवादमावयो ज्ञानयज्ञेन तेनाहमिष्टस्वयामिति मे मति श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शिवान् लोकान् प्राप्नुयात् पुण्यकर्माणां कच्चिदेतृतं पार्थ त्वैकाग्रेण चेतसा कच्चित् ज्ञानसमूहः प्रणष्टस्ते धनञ्जय अर्जुनवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्ध्यः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममस्रमद्भुतं रोमहर्षणं व्यासप्रसादाच्छ्रुतवानेति
तद्गृहामहं परं योगम योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं। राजन् संस्मृत्य संवादमिममद्भुतं केशवादुन्यो पूर्णमहिष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरे। विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीबीजो भूतिर्ध्रुवा नीतिर्मति मम। जय महाराज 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 जय महाराज। ओम जय भगवद गीते जय भगवद गीते हरि कमल विहारिणे सुंदर सुपुनीते जय भगवद गीते जय भगवद गीते कर्म मर्म प्रकाशनी कामाशक्ति हरा तत्व ज्ञान विकासनी विद्या ब्रह्मा परा जय भगवद गीते निश्चल भक्ति विधायनी निर्मल मलहारी शरण रहस्य प्रदानी सर्वविधि सुखकारी जय भगवद गीते राग द्वेष विदारिणी कारिणी मोद सदा भव भय हारिणी तारिणी परमानंद प्रदा जय भगवद गीते आसुर भाव विनाशिनी नाशिनी तम रजनी देवी सद्गुणदानी हरि रसिका सजनी जय भगवद गीते समता त्याग सिखावनी हरिमुख की वाणी सकल शास्त्र की स्वामी श्रुतियों की रानी जय भगवद गीते दया सुधा बरसावनी मात कृपा कीजिए हरिपद प्रेम दान कर अपनों कर लीजिए जय भगवद गीते हरि आप कमल विहारिणी सुंदर सुपनीते जय भगवद गीते जय महाराज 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 जय महाराज